नमस्सर्वेभ्यः। भाषापाकः प्रथमः इत्यस्य अद्य 17 पाठः। येनाक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। भाषापाकः प्रथमः इत्यस्मिन् पुस्तके विद्यमानेषु प्रकरणेषु अन्तिमं प्रकरणं प्रयोगविचारः इति अधीयमानमस्ति। अद्य प्रयोगविचारः इत्यस्मिन् प्रकरणे द्विकर्मकधातूनां विषये कर्मणि प्रयोगः कथं भवति तस्य किञ्चित् अध्ययनं कुर्मः। भाषापाकः प्रथमः इत्यस्मिन् पुस्तके विद्यमानः 69तमः पाठः। अस्मिन् पाठे द्विकर्मकधातूनां विषये कर्मणि प्रयोगः कथं क्रियते तस्मिन् सन्दर्भे विस्तरेण चर्चा कृता वर्तते। पूर्वम् अस्माभिः द्विकर्मकधातूनां विस्तरेण अध्ययनं कृतं। तत्र मया पाठिताः ये केऽपि बिन्दवः सन्ति तेषां सर्वेषां सम्यक् रूपेण अवगमनं भवति चेद् एव अद्यतनपाठस्य आशयः अस्माभिः ज्ञातुं शक्यः। अतः किञ्चित् द्विकर्मकधातूनां यद् अध्ययनम् अभवत् तस्य झटिति पुनरावर्तनं कृत्वा अग्रे सरामः। तत्र आहत्य 16 द्विकर्मकधातवः सन्ति। सिद्धान्तकौमुद्यां कारिकारूपेण परिगणिताः वर्तन्ते। दुह्याच् पच् दण् ऋधि प्रच्छि चिप्रुषा सुजी मथ मूषां कर्मयुक् स्यादकथितं तथा स्यान्निरु कृष्वहाम्. This shloka must be memorized by everybody. I assume many of you would have already memorized it. अस्यां कारिकायाम् आहत्य 16 धातवः वर्तन्ते। एते धातवः तथा च एतेषाम् अर्थे प्रयुक्ताः अन्ये अपि धातवः द्विकर्मकाः सन्ति। एतेषां धातूनां विषये कर्मद्वयं भवितुमर्हति। प्रधानं कर्म तथा च गौणं कर्म। प्रधानं कर्म इत्युक्ते तत्कर्मपदं यस्य अन्यकारकेण निर्देशः न सम्भवति। यथा माता पुत्रं गृहं नयति इत्यत्र पुत्रम् इति शब्दस्य नित्यं कर्मत्वेन एव निर्देशः भवति। अन्यकारकेण तस्य निर्देशः न सम्भवति। अतः अत्र माता पुत्रं गृहं नयति इत्यस्मिन् वाक्ये पुत्रम् इत्यस्य प्रधानं कर्म इति नाम्ना ज्ञानं भवति। तस्मिन्नेव वाक्ये विद्यमानं गृहम् इति पदम् अधिकरणकारकेण अपि निर्देष्टुं शक्यं। यथा माता पुत्रं गृहे नयति। अतः इदं गृहम् इति पदं गौणं कर्म इति नाम्ना ज्ञायते। तस्मिन् समये अपि मया उक्तं माता पुत्रं गृहे नयति इत्यत्र गौणं कर्म नास्ति। It is incorrect to say गृहे is a gauna karma. Why? Because गृहे is not even a karma at all. It is adhikarana. तस्य अधिकरणत्वेन निर्देशः न क्रियते न इष्यते चेत् कर्मत्वेन यदा निर्देशः भवति तदा तस्य गौणं कर्म इति संज्ञा दीयते। अतः माता पुत्रं गृहं नयति इत्यत्र पुत्रम् इति प्रधानं कर्म, गृहम् इति गौणं कर्म। गौणकर्मणः अन्यकारकेण अपि निर्देशः सम्भवति। केन कारकेण निर्देशः सम्भवति इति सर्वं तत्र निश्चितमस्ति। तस्य सर्वाणि अपि उदाहरणानि अस्माभिः क्रमेण विस्तरेण पठितानि। अन्तिमः बिन्दुः द्विकर्मकधातूनां विषये द्वे कर्मपदे आवश्यके एव इति न। माता पुत्रं ग्रामं नयति इति साधुवाक्यमस्ति। माता पुत्रं नयति इति अपि साधुवाक्यं। माता ग्रामं नयति इति अपि साधुवाक्यं। माता नयति सर्वाणि अपि साधूनि वाक्यानि सन्ति। यत्र कर्मपदस्य विवक्षा नास्ति तत्र कर्मपदं न प्रयुज्यते। यत्र एकस्यैव कर्मपदस्य विवक्षा अस्ति
तत्र एकमेव कर्मपदं प्रयुज्यते। अनेन प्रकारेण द्विकर्मकधातूनां विषये धातूनाम् अर्थाः, तेषां प्रयोगाः, तत्र प्रधानं कर्म, गौणं कर्म, तस्य उदाहरणानि, गौणकर्मणः अन्यत् कारकम् इति सर्वं पूर्वस्मिन् वर्गे अस्माभिः अधीतम्। इदानीम् अग्रे सरामः। अद्यतनपाठे द्विकर्मकधातूनां यानि वाक्यानि तेषां कर्मणि परिवर्तनं कथं भवति इत्यस्मिन् विषये अधिकं जानीमः। किमर्थम् अयं प्रश्नः इति चेत् तत्र कर्मद्वयं वर्तते, पुत्रं तथा गृहम्। अतः तत्र कर्मणि प्रयोगे कथम् एतयोः द्वयोः अपि कर्मपदयोः परिवर्तनं भवति इति प्रश्नः उदेति। तत्र प्रारम्भे कश्चन सरलः विषयः। यथा मया अत्र अन्तिमे विषये उक्तं, द्विकर्मकधातूनां योगे द्वे कर्मपदे एव आवश्यके इति न, कुत्रचित् एकं कर्मपदं विद्यते चेदपि तादृशं वाक्यम् अवश्यं साधुत्वं प्राप्नोति। अतः तादृशानां वाक्यानां विषये आदौ किञ्चित् चिन्तनं कुर्मः। यदि वाक्ये द्विकर्मकधातुः एकेन एव कर्मपदेन सह प्रयुक्तः वर्तते, प्रधानं कर्म भवेत्, गौणं कर्म भवेत्, तत् चिन्तनं नास्ति, एकम् एव कर्मपदमस्ति, तर्हि तत्र कर्मणि प्रयोगे सामान्यवाक्यसदृशम् एव तस्य परिवर्तनम् अपि भवति। कर्मपदस्य नित्यं प्रथमा विभक्तिः भवति, कर्तृपदस्य नित्यं तृतीया विभक्तिः भवति, क्रियापदं कर्मपदम् एव अनुसरति। तत्र द्विकर्मकत्वस्य चिन्तनम् एव न आवश्यकम्। If a dvikarmaka dhatu does not use its power of bringing in two karmapadas, then we don't need any special treatment. अध्यापकः प्रश्नं पृच्छति। वस्तुतः तत्र पृच्छति इति द्विकर्मकप्रयोगः अस्ति। अध्यापकः छात्रं प्रश्नं पृच्छति इति प्रयोगः सम्भवति, परन्तु तादृशः प्रयोगः न कृतः। अध्यापकः प्रश्नं पृच्छति इत्येव प्रयोगः। अतः तत्र कर्मणि प्रयोगे प्रश्नम् इति एकमेव कर्म, तत् गौणम् अस्ति उत प्रधानम् अस्ति, तस्य चिन्तनं नावश्यकं। तस्य सामान्यप्रयोगवत् एव परिवर्तनं कृत्वा प्रश्नम् इत्यस्य स्थाने प्रथमैकवचनं प्रश्नः, अध्यापकेन प्रश्नः पृच्छते इति रूपं सम्भवति। अध्यापकः छात्रं पृच्छति, तदेव यद्यपि अत्र केवलं गौणं कर्म अस्ति, अत्र प्रधानं कर्म न विद्यते, तथापि एकमेव कर्मपदमस्ति, अतः तत्र प्रधानत्वस्य गौणत्वस्य वा चिन्तनं नावश्यकम्। अध्यापकेन छात्रः पृच्छते। तृतीयम् उदाहरणम्, अध्यापकः छात्रात् प्रश्नं पृच्छति। अत्रापि केवलं प्रधानं कर्म एव अस्ति, अस्मिन् वाक्ये गौणं कर्म न विद्यते, छात्रशब्दस्य अपादाने प्रयोगः कृतः अस्ति। अतः अध्यापकेन छात्रात् प्रश्नः पृच्छते। अनेन प्रकारेण यत्र वाक्ये एकमेव कर्मपदं विद्यते, तत्र विशिष्टं किमपि चिन्तनं नावश्यकं। सामान्यरूपेण यथा कर्मणि प्रयोगे परिवर्तनं भवति, तथैव अत्रापि परिवर्तनं क्रियते। प्रश्नः कुत्र उदेति? यदि वाक्ये द्विकर्मकधातोः योगे द्वे कर्मपदे प्रयुक्ते स्तः, if you have both the karmapadas, अध्यापकः छात्रं प्रश्नं पृच्छति, इदानीं प्रश्नः उदेति। किं करणीयम्? अध्यापकेन, दिस् इस् ऑब्वियस। सिमिलर्ली पृच्छति विल बिकम पृच्छते, कर्मणि प्रयोगः अस्ति, परन्तु छात्रम् इत्यस्य स्थाने छात्रः इति करणीयम् उत छात्रम् इत्येव भवेत्। प्रश्नम् इत्यस्य स्थाने प्रश्नः इति करणीयम् उत प्रश्नम् इति भवेत्। अयं प्रश्नः अत्र उदेति। अतः यत्र वाक्ये द्विकर्मकधातूना सह द्वे कर्मपदे प्रयुक्ते स्तः, तत्र एतादृशः प्रश्नः उदेति। अस्य प्रश्नस्य इदानीम् अस्माभिः समाधानं करणीयम्। अस्मिन् विषये किञ्चित् अधिकं ज्ञेयम्। तत्र अस्य प्रश्नस्य उत्तरार्थम् एका कारिका पाठ्यते। गौणे कर्मणि दुह्यादेः प्रधाने नीरुकृष्वहाम्
विभक्तिं प्रथमां विद्यात् प्रयोगे कर्मणि तथा. Just to be clear, only the first part of this shloka is the actual karika. The second part is just written by me. You won't find it in any books or anything. So, gaune karmani duhyadehe pradhane nirukrushvaham vibhaktim prathamam vidyat prayoge karmani tatha. कहा अर्थः विभक्तिं प्रथमां विद्यात् कर्मणि प्रयोगे. कर्मणि प्रयोगे प्रथमा विभक्तिः कुत्र भवति? प्रधानकर्मपदमस्ति तत्र प्रथमा विभक्तिः भवति, उत गौणकर्मपदमस्ति तत्र प्रथमा विभक्तिः भवति, उत द्वयोः अपि कर्मपदयोः विषये प्रथमा विभक्तिः भवति इति प्रश्ने प्राप्ते किम् उत्तरम्? गौणे कर्मणि दुह्यादेः प्रधाने निरुकृष्वहाम् इति तत्र उत्तरम्. कः अर्थः? द्विकर्मकधातूनां या आवली अस्माभिः दृष्टा तस्याम् आवल्यां किमस्ति? आहत्य 16 धातवः, परन्तु एते क्रमेण संस्थापिताः न वर्तन्ते. आदौ केवलं 12 धातवः सन्ति, तदनन्तरम् अन्ते 4 धातवः पाठिताः वर्तन्ते. So the 16 verbs are not continuous. You have 12 verbs. Then there is some auxiliary information. Karma yuksyaadakatitham tatha syat. And then there are 4 verbs at the end. Etadrusham vibhagadvayam kimartham krutam iti chet. Karmani prayoge. Specifically when it comes to karmani prayoga, this first group of 12 verbs behaves in one way. And this next group of 4 verbs behaves in a different way. Gaune karmani duhyadehe. Duhyadi ityukte duha yacha pacha danda rudhi prachi chi bru shasu ji matha musha. All these 12 are collectively being referred as duhyadihi. गौणे कर्मणि दुह्यादेः इत्यस्य अर्थः एते ये सर्वे दुह्यादिधातवः 12 धातवः सन्ति, एतेषां कर्मणि प्रयोगे प्रथमा विभक्तिः गौणकर्मपदस्य विषये भवति. एतेषां सर्वेषां 12 धातूनां विषये कर्मणि प्रयोगः यदा क्रियते तदा कारिकायां किमुच्यते? गौणे कर्मणि दुह्यादेः. गौणकर्मणः विषये प्रथमा विभक्तिः, प्रधानकर्मणः विषये द्वितीया विभक्तिः. And the exact reverse happens for the remaining 4. नीरुकृष्वहाम्. प्रधाने नीरुकृष्वहाम् प्रथमां विभक्तिं विद्यात्. For the remaining 4 dhatus, नीरुकृष्वः एतेषां कर्मणि प्रयोगे प्रधाने प्रथमा विभक्तिः भवति, प्रधानकर्मणः प्रथमा विभक्तिः, गौणकर्मणः द्वितीया विभक्तिः. Now you will understand that in order to have proper mastery over the concept of dvikarmaka dhatus, it is just not sufficient to know which dhatus are dvikarmaka, but it is also required to know which karma pada becomes the pradhana karma, which karma pada becomes the gauna karma. Kimartham? Karmani prayoge tatra bhedah asti. दुह्यादीनां विषये केवलं गौणकर्मणः प्रथमा विभक्तिः भवति. नीरुकृष्वहाम् इत्येतेषां विषये केवलं प्रधानकर्मणः प्रथमा विभक्तिः भवति. You do not simply convert both the karma padas into prathama. Only one goes in the prathama, remaining remains in the dvitiya. What goes in the prathama depends on which group this dhatu belongs to. For the first 12, the gauna karma goes in the prathama. For example, adhyapakah chhatram prashnam pruchhati. अत्र अस्मिन् वाक्ये गौणं कर्म किं? छात्रम् इति गौणं कर्म. तस्य अपादानत्वेन अपि प्रयोगः सम्भवति. अध्यापकः छात्रात् प्रश्नं पृच्छति. अतः
छात्रम इति गौणकर्म तस्य प्रथमा विभक्तिः भवति। अध्यापकेन, सो तृतीया इज देयर, छात्रम इत्यस्य स्थाने छात्रः प्रथमा विभक्तिः भवति। प्रश्नम रिमेन्स अनचेंज्ड, पृच्छते। अध्यापकेन छात्रः प्रश्नं पृच्छते। All other configurations are wrong. You cannot say अध्यापकेन प्रश्नः छात्रं पृच्छते. You cannot say अध्यापकेन छात्रः प्रश्नः पृच्छते. You cannot say अध्यापकेन छात्रं प्रश्नं पृच्छते. The only acceptable combination is the छात्रम, which is the gauna karma, goes in the prathama vibhakti. Adhyapakena chhatraha prashnam pruchhate. More importantly, the kriyapada pruchhate behaves like the karma which has gone into prathama. अत्र छात्रः इति प्रथमायाम् अस्ति, अतः अत्र क्रियापदस्य पुरुषः, क्रियापदस्य वचनं गौणकर्मपदं यस्य प्रथमा विभक्तौ प्रयोगः कृतः अस्ति तम् अनुसरति. The kriyapada will behave like an entity which is in the prathama vibhakti. This is independent of the dvikarmaka business. Even in the kartari prayoga, we say Ramaha pathati, Ramaha pathanti. In the karmani prayoga, we say Ramena pathaha pathyate, Ramena pathaha pathyante. Whatever word is in the prathama vibhakti, the kriyapada will behave like that. Ataha अध्यापकेन छात्रः प्रश्नं पृच्छते. अध्यापकेन छात्रौ प्रश्नं पृच्छ्येते. अध्यापकेन छात्राः प्रश्नं पृच्छन्ते. The vachanam of prashnam does not matter. Only the vachanam of chhatra matters for the verb form. Ataha अध्यापकेन छात्रः प्रश्नं पृच्छते, प्रश्नौ पृच्छते, प्रश्नान् पृच्छते. If you change the prashna into bahuvachanam, nothing is going to change in the kriyapadam. But if you change chhatraha, pruchhate is going to change accordingly. एतत् सर्वं दुह्यादीनां विषये आसीत्. गौणकर्मणः प्रथमा विभक्तिः, प्रधानकर्मणः द्वितीया विभक्तिः. तत्र अवशिष्टाः चत्वारः धातवः. प्रधानकर्मणः प्रथमा विभक्ति, गौणकर्मणः द्वितीया विभक्ति. यथा माता पुत्रं गृहं नयति. अत्र किमस्ति? गृहम् इति गौणं कर्म, माता पुत्रं गृहे नयति इति प्रयोगः सम्भवति. अतः गृहम् इति गौणं कर्म, पुत्रम् इति प्रधानं कर्म. अत्र प्रधानकर्मणः प्रथमा विभक्तिः भवति. मात्रा, so that will go in तृतीया. मात्रा पुत्रः गृहं नीयते. पुत्रम् इत्यस्य स्थाने पुत्रः, तस्य प्रथमा विभक्तौ प्रयोगः भवति. गृहम् इत्यस्य तु द्वितीया विभक्तौ एव प्रयोगः. नयति इत्यस्य स्थाने नीयते. मात्रा पुत्रः गृहं नीयते. अत्रापि क्रियापदं प्रथमा विभक्त्यन्तं पदम् एव अनुसरति. मात्रा पुत्रौ गृहं नीयेते. मात्रा पुत्राः गृहं नीयन्ते. अनेन प्रकारेण अत्र प्रयोगाः सम्भवन्ति. So what is the takeaway message? The dvikarmaka dhatus behave very typically in the karmani prayoga. Duhyadinam vishaye gauna karmanah prathama. So the first 12 dhatus, gauna karma gets the prathama. The last 4 dhatus, pradhana karma gets the prathama. This karika is extremely helpful in this context. Please make sure to memorize this. गौणे कर्मणि दुह्यादेः प्रधाने निरुकृष्वहां विभक्तिं प्रथमां विद्यात् प्रयोगे कर्मणि तथा. कर्मणि प्रयोगे विद्यात् इत्युक्ते जानातु, अंडरस्टैंड दिस, जानीयात् इति अर्थः. कर्मणि प्रयोगे प्रथमां विभक्तिं भवान् कुत्र जानीयात्?
where you will understand or put the prathama vibhakti कर्मणि प्रयोगे प्रथमां विभक्तिं भवान् कुत्र जानीयात् गौणे कर्मणि दुह्यादेः दुह्यादीनां विषये गौणं यत् कर्म तत्र प्रथमा विभक्तिः नीरुकृष्वहाम् इत्येतेषां विषये प्रधानं यत् कर्म तत् प्रथमा विभक्ति rest will be dvitiya as usual. It's not being indicated in the shloka. So now what we will do is repeat the same exercise. We will take all the 16 dhatus, understand the karmani prayoga, force our brain to process the sentence and find out which is the gauna karma and which is the pradhana karma, and then see how the karmani prayoga happens, how the gauna karma gets converted to prathama in first 12 cases, how the pradhana karma gets converted into prathama in the remaining 4 cases. Prarabhamahe. Now this time is going to be faster because we already know the sentences in the first column. We have to focus in the second column. So तत्र कर्तरि प्रयोगः प्रथमे स्तम्भे कर्मणि प्रयोगः द्वितीये स्तम्भे दुह इति धातुः गोपालः गां पयः दोग्धि तत्र गां इति गौणं कर्म तस्य पंचमी विभक्त्या अपादानकारकेण अपि प्रयोगः संभवति गोपालः गोः पयः दोग्धि इति प्रयोगः अतः तत्र गां इति गौणं कर्म तस्य प्रथमायां परिवर्तनं भवति गौः इति तस्य प्रथमा एकवचनं पयः इति अत्र अस्मिन् वाक्ये द्वितीया एकवचनमस्ति पयः पयसि पयांसि पयः पयसि पयांसि अतः तत्र द्वितीया एकवचने एव तत्र तस्य प्रयोगः भवति गोपालेन गौः पयः दुह्यते. The sentences are going to be cryptic. The only way you can familiarize yourselves with them is keep on reading them again and again and again. याच इति धातुः वामनः बलिं वसुधां याचते और अर्थयते तत्र बलिम् इति गौणं कर्म बलेः इति अपि प्रयोगः संभवति अतः तस्य प्रथमायां परिवर्तनं वामनेन बलिः वसुधां remains as it is vasudham yachate and arthyate. In all this circus of converting one thing into prathama and retaining other thing into dvitiya, don't forget that the verb form must be converted to karmani prayoga. Otherwise, vamanaha becomes vamanena, balim becomes balihi, vasudham remains vasudham, and you will forget converting the verb form. So verb form must be converted from the kartari prayoga to karmani prayoga. Vamanena balihi vasudham not yachate, yachyate, not arthayate, arthyate. So कर्मणि परिवर्तनम् अपि तत्र क्रियापदस्य करणीयम्. तृतीयः धातुः पच इति पाचकः तण्डुलान् ओदनं पचति तत्र तण्डुलानाम् ओदनं पचति इति अपि प्रयोगः अस्ति अतः तण्डुलान् इति गौणं कर्म तस्य प्रथमायां प्रयोगः. You are only allowed to change the vibhakti, you cannot change the vachana. So तण्डुलान् इति द्वितीया बहुवचने अस्ति तस्य स्थाने तण्डुलाः इति प्रथमा बहुवचने प्रयोगः. ओदनम remains unchanged and now the kriya padam will be pachyante. प्रथमा विभक्तौ तण्डुलाः इति बहुवचने प्रयोगः अस्ति अतः पच्यन्ते इति क्रियापदस्य अपि बहुवचने प्रयोगः क्रियते. In the kartari prayoga there is ekavachanam, in the karmani prayoga you see a bahuvachanam because tandulaha iti bahuvachane asti pachakena tandulaha udhanam pachyante. चतुर्थः धातुः दण्ड राजा गर्गान् शतं दण्डयति तत्र राजा गर्गेभ्यः शतं दण्डयति इति अपि प्रयोगः संभवति अतः गर्गान् इति गौणं कर्म तस्य प्रथमा विभक्तौ प्रयोगः द्वितीया बहुवचनम् इत्यस्य स्थाने प्रथमा बहुवचनं राज्ञा गर्गाः शतं दण्ड्यन्ते. Because gargaha is in the bahuvachanam, dandyante iti atra bahuvachane asti. By the way, one side note, this is not there for your Bhasha Paka exam, but I'll just give an additional piece of information. Do you know what is the pratipadikam over here in gargan? It is not garga,
It is not gargaha, gargau, gargaha, gargam, gargau, gargan. The pratipadikam over there is gargya. Gargya means people from the Garga lineage. So Gargyaha, Gargyau, Gargaha. Very specific word. The forms are very cryptic. Gargyaha, Gargyau, Gargaha. Gargyam, Gargyau, Gargan. गार्ग्येण गार्ग्याभ्याम गर्गैः अनेन प्रकारेण प्रयोगाः संभवन्ति. So this bahuvachanam column behaves very weirdly. That is what you see over here. Raja gargan shatam dandayati. अत्र वस्तुतः अस्य एकवचनं किमस्ति? गार्ग्यं गार्ग्यौ गर्गान् इति अस्य एकवचन द्विवचन बहुवचन रूपाणि भवन्ति. अतः प्रथमायामपि गार्ग्यः गार्ग्यौ गर्गाः इति भवति. All this is completely out of scope. Those of you who learn little bit of advanced grammar will probably at some point in time learn more about this. For now, this much is sufficient. Agre saramaha. Agrimah dhatuhu rudha iti gopalaha gam vrajam avarunadhi. Atra vrajam iti gaunam karma. Vraja is the name of a town. Tatra gopalaha gam vraje avarunadhi iti api prayogaha bhavati. This sentence is very special because in all the remaining sentences, the general style is that the gauna karma is used first. Gopalaha gam payaha, vamanaha balim vasudham, pachaka tandulam odanam. So students sometimes undergo a misunderstanding that the first word will be gaunam karma, the second will be pradhanam karma. This sentence clarifies that misunderstanding. Gopalaha gam vrajam avarunabhi iti सामान्य रूपेण यदा वाक्यं लिख्यते तदा गाम इति प्रधानं कर्म आदौ प्रयुज्यते, व्रजम इति गौणं कर्म अनन्तरं प्रयुज्यते. Which is first and which is second doesn't really matter. Which is gaunam and which is pradhanam matters. So vrajam iti gaunam karma tasya prathmayam prayogaha vrajaha iti tatra rupam bhavati gopalena gam. So gam remains unchanged. Gopalena gam vrajaha avarudhyate. अवरुणद्धि इत्यस्य कर्मणि प्रयोगे अवरुध्यते इति रूपम्. अग्रे प्रच्छ इति धातुः पान्थः माणवकं पन्थानं पृच्छति. तत्र पान्थः माणवकात् पन्थानं पृच्छति इति प्रयोगः अपि सम्भवति. अतः माणवकम् इति गौणं कर्म तस्य प्रथमायां प्रयोगः पान्थेन माणवकः पन्थानं. पन्थाः पन्थानौ पन्थानः पन्थानं पन्थानौ पथः. पथिन् इति शब्दस्य विशिष्टानि एतानि रूपाणि सन्ति. तत्र द्वितीया एकवचनं पन्थानम् इति. तत्र तस्य परिवर्तनं न भवति, तत् प्रधानकर्मरूपेण प्रयुज्यते. पान्थेन माणवकः पन्थानं पृच्छते. अग्रिमः धातुः छि इति वटुः वृक्षं फलानि अवचिनोति. अत्र वृक्षम् इति गौणं कर्म, वटुः वृक्षात् फलानि अवचिनोति इति प्रयोगः अपि सम्भवति. अतः तस्य स्थाने प्रथमा विभक्तिः वटुना वृक्षः फलानि अवचीयते. फलानि रिमेन्स इन द बहुवचनं, परन्तु तत्र द्वितीया विभक्तिः अस्ति. अतः क्रियापदस्य तेन सह तादृशः अन्वयः न भवति. अवचीयते इत्यत्र एकवचनं वृक्षः इत्यस्य आधारेण एव क्रियते. वटुः वृक्षान् फलानि अवचिनोति. He picks the fruits from many trees. इति यदि स्यात् तर्हि वटुना वृक्षाः फलानि अवचीयन्ते इति बहुवचने प्रयोगः सम्भवेत्. अग्रिमः धातुः. So we had duha yacha pachadanda rudhi prachichi. The next set of dhatus bru shasa ji matha and musha. Tatra bru iti dhatuhu pita manavakam dharmam
ब्रूते, वदति, कथयति, वक्ति, निवेदयति एंड सो ऑन। तत्र माणवकाय धर्मं ब्रूते इति अपि प्रयोगः संभवति। माणवकम् इति गौणं कर्म, अतः तस्य प्रथमा विभक्तौ प्रयोगः पित्रा माणवकः धर्मं ब्रूते इत्यस्य स्थाने उच्यते। ब्रू धातोः वच धातु सदृशं कर्मणि प्रयोगे परिवर्तनं भवति। वदति इत्यस्य स्थाने उद्यते संप्रसारणं भवति। एवमेव वक्ति वच इति धातोः वक्ति इति रूपं भवति, तत्रापि उच्यते संप्रसारणं भवति। निवेदयति, निवेद्यते, कथयति, कथ्यते इति रूपाणि भवन्ति। शास टू इंस्ट्रक्ट, गाइड, टीच, शो द पाथ। गुरुः माणवकं धर्मं शास्ति। माणवकम् इत्यस्य स्थाने माणवकाय इति भवितुमर्हति। अतः तत्र माणवकम् इति गौणं कर्म, तस्य प्रथमायां प्रयोगः गुरुणा माणवकः धर्मं शास्यते। अग्रिमः धातुः जी। चैत्रः देवदत्तं शतं जयति। तत्र देवदत्तात् शतं जयति इति प्रयोगः संभवति। अतः देवदत्त इति शब्दस्य प्रथमायां प्रयोगः चैत्रेण देवदत्तः शतं जीयते। अग्रे मथ टू चर्न। सुरासुरगणः सुधां क्षीरनिधिं मथनाति। दिस इज 9th गण। क्रीणाति, जानाति, प्रीणाति, लाइक दैट, मथनाति। अत्रापि गौणं कर्म वाक्ये अनन्तरं प्रयुक्तं दृश्यते, तस्य अधिकरणे अपि प्रयोगः संभवति। नॉट अपादान, अधिकरण। As I mentioned earlier, mathnati does not directly mean to extract. It means only to churn and probably bring on the top or collect at one place. So surasuraganah क्षीरनिधौ सुधाम मथनाति। तत्र अधिकरणे प्रयोगः, अतः क्षीरनिधिम् इति गौणं कर्म, तस्य प्रथमा विभक्तिः सुरासुरगणेन सुधां क्षीरनिधिः मथ्यते। मथ्नाति इत्यस्य स्थाने मथ्यते इति भवति। अस्याम् आवल्यां विद्यमानः अन्तिमः धातुः मुष, टू स्टील। यज्ञदत्तः देवदत्तं शतं मुष्णाति, चोरयति, लुण्ठति, लुण्टति इति भिन्नाः प्रयोगाः सम्भवन्ति। तत्र देवदत्तं शतं मुष्णाति इत्यस्य स्थाने देवदत्तात् शतं मुष्णाति इति प्रयोगः अपि सम्भवति। अतः देवदत्त इति गौणं कर्म, तस्य प्रथमा यज्ञदत्तेन देवदत्तः शतं मुष्यते, चोर्यते, लुण्ठ्यते, लुण्ट्यते एंड सो ऑन। अनेन प्रकारेण अत्र आवल्यां विद्यमानाः आदिस्थाः 12 धातवः गौणे कर्मणि दुह्यादेः इति नियमम् अनुसृत्य गौणकर्मणः प्रथमायां प्रयोगं कृत्वा कर्मणि प्रयोगे प्रयुज्यन्ते। The gauna karma becomes prathama, the pradhana karma remains in the dvitiya. Coming to the last four, pradhani nirhu krushvaham. For the last four, our thinking process will get completely reversed. Idanim pradhanam yat karma tasya vishaye eva prathama vibhaktihi karmani prayoge bhavet, गौणकर्मणः प्रथमा विभक्तिः न भवेत्. These examples all look almost identical. So if you remember these specific examples, you will not have any confusion. Remember these specific examples along with the dhatus. एतेषां विषये प्रधानकर्मणः प्रथमा, अन्ये ये केऽपि धातवः सन्ति तेषां विषये तु गौणकर्मणः एव प्रथमा. अतः अत्र नीरु कृशवः सर्वेपि गत्यर्थकाः एव धातवः, परन्तु सूक्ष्मः अर्थभेदः अस्ति. नी मीन्स टू कैरी, रू मीन्स टू ड्राइव टुवर्ड्स, कृश मीन्स टू पुल, वह मीन्स टू ट्रांसपोर्ट.
So Chaitraha Gramam Ajamnayati. Now here I have highlighted the Pradhana Karma. Chaitraha Grame Ajamnayati iti prayoga api sambhavati. अतः ग्रामम इति गौणम कर्म, अजाम इति प्रधानम कर्म. That pradhana karma goes in the prathama now. Chaitrena gramam ajaniyate. If this chaitra is taking two goats, then the kartari prayoga will be chaitraha gramam ajenayati. Aja, aje, ajaha, ajam, aje, ajaha. Ajenayati. The karmani prayoga will be chaitrena gramam ajeniyete. एवमेव बहुवचनस्य उदाहरणं चैत्रः ग्रामम् अजाहानयति, चैत्रेण ग्रामम् अजाहानीयन्ते इति प्रयोगः जायते. Same example for all four. Chaitraha gramam ajam harati, chaitrena gramam aja hriyate. Chaitraha gramam ajam karshati, chaitrena gramam aja krushyate. कर्षति इत्यस्य कृष्यते इति भवति. चैत्रः ग्रामम् अजां वहति, चैत्रेण ग्रामम् अजा उह्यते. वह इत्यस्य सम्प्रसारणं कृत्वा उह्यते इति भवति. अनेन प्रकारेण अत्र अस्मिन् पाठे द्विकर्मकधातूनां विषये कर्मणि प्रयोगे कथं कस्य कर्मपदस्य प्रथमा विभक्तिः, कस्य कर्मपदस्य द्वितीया विभक्तिः इति सर्वं चर्चितम् अस्ति. सः विषयः अस्माभिः विस्तरेण, so I have elaborated it in much more way than what is there in the book. The book does not give all these 16 examples. It gives a handful of them and says you can do the remaining on your own. परंतु अत्र सर्वेषाम् अपि षोडशानां धातूनां प्रत्येकम् एकं वाक्यं स्वीकृत्य तस्य कर्मणि प्रयोगः कथं भवति इति सर्वम् अत्र अस्मिन् पाठे अस्माभिः विस्तरेण चर्चितं वर्तते. अत्रैव भाषापाकः प्रथमः इत्यस्मिन् पुस्तके विद्यमानः 69तमः पाठः समाप्तः. भाषापाकः प्रथमः इत्यस्मिन् पुस्तके विद्यमानः 70तमः पाठः कर्मवाच्यं, भाववाच्यं, कर्तृवाच्यम् इत्येतेषां शब्दानां साधुत्वम् अस्ति वा इत्यस्मिन् विषये किञ्चित् स्पष्टीकरोति. तत्र सर्वप्रथमं तु all these words, they are typically used in regional languages. For example, very popular in Marathi, कर्मवाच्य, कर्तृवाच्य, भाववाच्य एतादृशाः शब्दाः संस्कृते अनुचिताः सन्ति. कर्मवाच्य एवमेव कर्तृवाच्य एवमेव भाववाच्य इति सर्वे शब्दाः असाधवः संस्कृते. किमर्थमिति चेत् तत्र कथं विग्रहः क्रियते इति किञ्चित् चिन्तनं कुर्मः. कर्म वाच्यम् अस्मिन् इति तत्र कथञ्चित् विग्रहः सम्भवति. कर्म वाच्यम् अस्मिन् प्रयोगे, अस्मिन् वाक्ये, अस्मिन् उदाहरणे इति अवशिष्टं. तस्य अग्रे अध्याहारः कर्तुं शक्यः. परन्तु कर्म वाच्यम् अस्मिन्, वाच्यम् मीन्स् बीइंग स्पोकन. कर्मणि प्रयोग means what? Karma is being spoken primarily. Kartari prayoga means what? Karta is being spoken primarily. So karma vachyam asmin. Karma ityasya मुख्य रूपेण यस्मिन् वाक्ये निर्देशः क्रियते इति विग्रहं कृत्वा यदि समासः करणीयः तर्हि तत्र वाच्यम् इति शब्दः विशेषणरूपेण स्वीक्रियते. कीदृशं कर्म? वाच्यं कर्म. What kind of karma is there? It is a spoken karma. Karma cannot be the Visheshana because it is the main entity. The karma has been decorated with the fact that this karma is being highlighted versus it is not being highlighted. अतः अत्र कर्मपदं वाच्यम् अस्ति
इति उक्त्वा वाच्यम् इति शब्दस्य विशेषणरूपेण प्रयोगः क्रियते. This is a little hard for students to understand many times purely because of the kind of arrangement of words in the sentence. People think that karma becomes the visheshana, karma iti vachyam, etadrishah visheshana visheshya prayogaha न संभवति. Karma is the visheshya, कीदृशं कर्म तर्हि वाच्यं कर्म. सो वाच्यम इति शब्दः तत्र विशेषणरूपेण स्वीक्रियते. अस्यां स्थितौ कर्मवाच्यम् अस्मिन् इत्यस्मिन् अर्थे यदा बहुव्रीहि समासः क्रियते तर्हि तत्र बहुव्रीहि समासे विशेषणं नित्यं पूर्वपदरूपेण प्रयोक्तव्यम् इति नियमः अस्ति. पीतम अंबरम यस्य सः. पीतम is the visheshanam, ambaram is the visheshyam. The cloth is being characterized by saying it is yellow. So पीतम अंबरम यस्य सः इत्यत्र पीतम इति विशेषणं तस्य पूर्वं प्रयोगः भवति. So we say पीतांबरः. We don't say अंबरपीतः, we say पीतांबरः. पीतांबरः इत्यत्र पीत इति विशेषणस्य पूर्वं प्रयोगः भवति. बहुव्रीहि समासे विशेषणं पूर्वपदरूपेण प्रयोक्तव्यम् इति नियमः अस्ति. अतः अत्र कर्म वाच्यम् अस्मिन्. So the sentence can be written in any way. You can say patihi sitayaha or you can say sitayaha patihi. The final form will be sita patihi. In the same way, ambaram pitam yasya saha or pitam ambaram yasya saha. The final form will be pitambara. In the same way, karma vachyam asmin iti vadamaha, वाच्यं कर्म अस्मिन् इति वदामः. समासस्य निर्माणं यदा भवति तदा वाच्यम् इत्यस्य पूर्वनिपातः comes in the first place in the samasa. So पूर्वनिपाते कृते कर्मन् इति शब्दस्य परनिपाते कृते तत्र प्रक्रियायां कश्चन अन्यः प्रत्ययः अपि विधीयते. So there are some handful of samasas where an extra pratyaya gets added. So अत्र प्रक्रियायां कप इति कश्चन नूतनः प्रत्ययः तत्र विधीयते. So how the entire configuration looks like? वाच्य इति पूर्वपदं, कर्मन् इति उत्तरपदं and क इति प्रत्ययः सर्वम् एकत्रीकृत्य वाच्यकर्मक इति शब्दः सिद्ध्यति. So कर्म वाच्य इति प्रयोगः असाधु अस्ति. वाच्यकर्मक इति प्रयोगः कर्तव्यः. एवमेव कर्तृवाच्य इति प्रयोगः असाधु अस्ति. वाच्यकर्तृक इति प्रयोगः करणीयः. भाववाच्य इति प्रयोगः असाधु अस्ति. वाच्यभावक इति प्रयोगः करणीयः. अनेन प्रकारेण वाच्यकर्तृक, वाच्यकर्मक, वाच्यभावक इति शब्दाः संस्कृते प्रयोक्तव्याः. Now obviously these words are not that familiar or not that easily understandable for somebody who just is very much used to karma vachya, kartru vachya, bhava vachya. So if you are a little hesitant of using these words, tesham sthane karmani prayogaha, kartari prayogaha, bhave prayogaha iti shabdaha api prayoktum shakyante. So karmani prayogaha iti ekam padam asti atra. Karmani prayogaha. So obviously you can have karmani and prayogaha as two different words. There is no harm in that. But if you want to do the samasta padam, you can still say karmani prayogaha. There is a saptami vibhakti present in between over here. That does not go away. You still say karmani prayogaha, kartari prayogaha, bhavi prayogaha. So in general, when a samasa happens, the vibhakti of the first pada is removed. So sitayaha patihi. We don't say sitayaha patihi. We say sita patihi. So the first word, the vibhakti is removed. Similarly, pitam ambaram yasya saha. We don't say pitam ambara. The pitam, the vibhakti is removed and we simply say pitambara. परंतु कुत्रचित् केषुचन समासेषु प्रथमपदस्य विभक्तिः न लुप्यते. प्रथमपदस्य विभक्तेः लोपः न भवति. That vibhakti pratyay remains as it is. So examples are karmani prayogaha, kartari prayogaha, bhave prayogaha. A few more examples that you are already aware of. Kanthe kalaha. It's a name of Shankara. Kanthe kalaha. Atmane padam.
परस्मैपदम्। सो आत्मने इति चतुर्थी विभक्तिः अस्ति, परस्मै इति चतुर्थी विभक्तिः अस्ति। Atmanepadam is a single word, it is a samastapadam. In the same way, Parasmaipadam is a samastapadam. परंतु तत्र प्रथमपदस्य विभक्तेः लोपः न कृतः दृश्यते। आत्मनेपदं परस्मैपदम्। अनेन प्रकारेण कर्मणि प्रयोगः, कर्तरि प्रयोगः, भावे प्रयोगः इति समस्तपदमस्ति। कर्मार्थे श्रितः इत्युक्ते कर्मार्थे कृतः प्रयोगः, सः कर्मणि प्रयोगः। अत्र समस्तपदं क्रियते चेदपि पूर्वपदस्य विभक्तेः लोपः न भवति। एवमेव कर्तृर्थे कृतः प्रयोगः कर्तरि प्रयोगः। So the technical division will be कर्तरि and प्रयोग। कर्तरि प्रयोगः कर्तरि प्रयोगः, कर्मणि प्रयोगः कर्मणि प्रयोगः। The way it is explained is कर्मार्थे कृतः प्रयोगः कर्मणि प्रयोगः, कर्तृर्थे कृतः प्रयोगः कर्तरि प्रयोगः, एवमेव भावार्थे कृतः प्रयोगः सः भावे प्रयोगः। अनेन प्रकारेण एते त्रयः शब्दाः सिद्ध्यन्ति। एतादृशम् अस्मिन् पाठे कर्मवाच्य, कर्तृवाच्य, भाववाच्य इत्येतेषां शब्दानाम् असाधुत्वम् उक्त्वा तेषां स्थाने वाच्यकर्मक, वाच्यकर्तृक, वाच्यभावक इति शब्दाः प्रयोक्तव्याः इति आदौ निर्दिश्य तदनन्तरं कर्मणि प्रयोगः, कर्तरि प्रयोगः, भावे प्रयोगः इत्येतेषां त्रयाणामपि शब्दानां साधुत्वं प्रतिपादितं वर्तते। अत्रैव भाषापाकः प्रथमः इत्यस्मिन् पुस्तके विद्यमानः 70तमः पाठः समाप्तः।